दुर्गा सप्तशती चण्डी पञ्चमोऽध्याय विनियोग ॐ अस्य श्री उत्तरचरित्रस्य रुद्रऋषि महासरस्वती देवता अनुष्टुप् छन्दे भीमाशक्ति बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगे ध्यानम् ॐ गण्डशूललानिमशङ्कमजले चक्रं धनु सामिकम् हस्ताब्दै ददतिं गणान्तविलसचिं सांस्कृतिं विप्रभावम् गौरीर्यसमुद्भवां त्रिजगतां मादारभूतां महापूर्वमन्त्रसरस्वती मन्वजे संवादिदैत्यार्दिनीम् ॐ क्लीं ऋषिर्वाच सुम्भनिशुम्भाभ्याम् असुराभ्यां सचीपदे त्रैलोक्यं मेघभागा च ऋतां मद्बलाश्रया तावेव सुरितां तद्वति कारं तथैवन्नं कविर्मतं याम्यं च सक्रान्ति वरुणस्य तावेव वनार्दे च सक्रतो वह्निर्गमं च ततो देवाभिनिर्धूत राज्यापराजिते ऋताधिकारात्रिदशा स्थाभ्यां सर्पनिराकृत मासुराभ्यां तां देवी स्मरन्ते पराजितम् अस्माकं वरो तत्तु यथा पशु स्मृता किल भवतां नाशयिष्यामि दक्षिणात् परमापदे इति कृतं मतिं देवां हिमवन्तं नगेश्वरं जगमुस्तत्रं ततो देवीं विष्णुमाया प्रतुष्टु देवोवाच नमो देवी महादेवी शिवाय सततं नमो नमो प्रकृतिभद्राय नियता प्रणता स्मृतां भद्राय नमो नित्याय गौरीदात्रे नमो नमो जिष्णे चन्द्ररूपिण्ये सुखाय सततं नमो कल्याण्ये प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः नैऋत्ये वो वृत्ते लक्ष्मी सर्वाण्यै नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्याते तथैव कृष्णाय उग्राय सततं नमः सौम्यातिरौद्राय नतास्तस्य नमो नमः नमो जगत्प्रतिष्ठाय देव्यै कृते नमो नमः देवी सर्वदेषु विष्णुमायादिसंविदा नमस्तस्यै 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 नमो नमः देवी सर्वदेषु चेतनत्वे विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वदेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वदेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु प्रीतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता
नमो तस्यै नमो तस्यै नमो तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमो तस्यै नमो तस्यै नमो तस्यै नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो तस्यै नमो तस्यै नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमो तस्यै नमो तस्यै नमो तस्यै नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः सिद्धिरूपेण या कृष्णमेतद् व्याप्यं स्थिता जगत् नमो तस्यै नमो तस्यै नमो तस्यै नमो नमः तथा सुरै पूर्वमभीष्टसंश्रया तथा स्वरेन्द्रेण दिनेषु सेविता करोतु सा न शुभेतुरेश्वरि शुभानि भद्राण्यभियन्तु तापदे या साम्प्रतं चोतदैत्या तापितये रश्माभिरीशा च सुरैः नमस्यते या च स्मृतां तत्क्षणमेवान्ति न सर्वापतु भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवा देवतानां देवानां तत्र पार्वती स्नातुमभ्यययो त्वयि जाह्नव्या नृपनन्दन साब्रवीत्तानसुरानं शुभ्रर्भवद्भिः प्रियतेऽत्र का शरीरकोशतस्य समोद्भूता बर्वी शिवा पुत्रं ममैतं क्रियते सुमदैत्यान् निराकृतये देवै समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यतस्य पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूषापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततो अम्बिकां परं रूपं विवृणां सुमनोहरं ददर्श चण्डमुण्डस्य ऋतु सुमुनिचुम्बयो ताभ्यां शुम्भाय चाख्यातम् अतीव सुमनोहरा ताभ्याः प्रेत्रीमहाराज भासयन्ति हिमाचलम् नैवं तादृकं क्वचित् ध्रुवं दृष्टं केनचिदोत्तमं ध्यायातां कापि देवी गृहतां सा सुरेश्वरी त्रिरत्नमति चार्वाङ्गी द्योतयन्ती दिशस्ति सा तु तिष्ठति दैत्येन्द्रं तं भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजास्वादिनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावत समानीतु गजरत्नं पुरन्दरात् पारिजाततरुसायं तथैव च श्रयाय विमानं अंशसंयुक्तं तिष्ठते तेङ्गणे रत्नभूतमियानीतं यदासीदेरसोद्भुतम् निधिरेशमा पद्मं समानीत धनेश्वरात् किञ्जल्किनी ददौ चाब्दि मालान् मलान् पङ्कजम् सत्रं ते वरुणं गे काञ्चन श्रावितिष्ठति तथाहं सेनन्दनो वरो ये पुरासि प्रजापते मृद्रुद्रकान्तिता नामं शक्तिरीश त्वयारिता पाशं सलीलराजस्य रातस्तु परिग्रहे शुम्भस्याब्धिजातस्य समस्तारत्नदातय मन्निरपि ददौ तुभ्यम् अग्निशोचे च भाससि एवं दैत्येन्द्रं रत्नानि समस्तान्यीरितानि ते त्रिरत्नमेषां कल्याणि त्वया कस्मान् गृह्यते श्रीवाच निशम्येति वचं शुम्भः सुतदा चण्डमुण्डयो प्रेषयामासं सुग्रीवं दूतं देव्यमासुरम् इति चेति च भक्तव्यं सा गत्वा वचनान् मम तथा चाभ्येति सम्प्रीता तथा कार्या त्वया लघु सा तत्रं गत्वा यत्रास्ते शैलदेशोऽतिशो वने सा देवी तां ततं प्राह सलक्षण मधुरया गिरा उवाच देवी दैत्येश्वरो शुम्भ त्रैलोकी परमेश्वर दूतोऽहं प्रेषितस्तेनं त्वशाकाशमयागत् अव्यहताज्ञां सर्वासु ये सदा देवयोनिषु उज्जिता किल दैत्यारि स यदाः शृणुषु तत्
मम त्रैलोक्यमखिलं मम देवावसानुगा यज्ञभागानहं सर्वान् पश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषत तथैव गजरत्नं च ऋत्वां देवेन्द्रवाहनम् शिरोदो मथनोद्भूतम् अश्वरत्नं ममामरै उच्चैस्रवसंसज्ञं तत्प्रणिपत्ति समर्पितम् यानि चान्यानि देवेषु तन्नर्वेश्वर्गेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने त्रिरत्नाम्भूतां त्वां देवी लोके मन्यामये वयं सा त्वमस्मानुपागच्छं यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुर्विक्रमं भजन्तं चञ्चलापाङ्गि रत्नभूतासि वह्यते परमैश्वर्यम् अतुलं प्राप्यसि मत्परिग्रहातं यददं बुद्धया समालोच्य मत्परिग्रहातं व्रजम् ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवतीं भद्रा येदं धारिते जगत् देवी उवाच सत्यमुक्तं त्वया नात्रं मिथ्या किञ्चित् तयोदितम् त्रैलोक्याधिपति शम्भो निशुम्भा चापि तादृशी किं तोत्रं यत् प्रतिज्ञातं मिथ्यां तत्क्रियते कथं श्रूयताम् अल्पबुद्धित्वा प्रतिज्ञा या कृता पुरा यो मां जयति संग्रामे यो मे दर्पव्यपोदे यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोत्रं निशुम्भो वामासुर मां जित्वा किं चिरेणात्रं पाणिगृहाणतु मे लघु ऋतुवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाकृते त्रैलोक्ये कम्पमातिष्ठे तदग्रे सुमनिशं मयो अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः प्रीतमेकिका इन्द्राद्या सकला देवा ततोर्येषां न संयुगे शुम्भादीनां कथं तेषां त्रिपुर्यास्यसि सम्मुखम् सा त्वं गजमयो भक्तं पार्श्वर्ये सुमनिशुम्भयो तेषाकर्षण निर्धूता गौरवामागमिष्यसि दिव्योवच एवमेतद्बले शुम्भो निशुम्भाश्चाति वीर्यवानं किं करोमि प्रतिज्ञामि यदा नालोचिता पुरा सा त्वं गच्छ मयोक्तं ते यदि सर्वमादृत तदा चक्ष्वा सुरेन्द्राय सचयुक्तं करोतु ततो इति श्रीमार्कण्डेय पुराणे सवर्णिके मनन्तरे देवी महात्म्ये दिव्याद्भुतसंवादो नाम 5मो अध्याय। जय काली।